संस्कृतस्य सदा भक्तो वन्दे संस्कृतमातरम्। संस्कृतस्य कृते जीवन् संस्कृतस्य कृते यजन् आत्मानम् आहुतं मन्ये वन्दे संस्कृतमातरम्। वन्दे संस्कृतमातरम्। धन्यवादः। महोदयायै धन्यवादः। इदानीम् अस्माकं साप्ताहिकमेलनस्य मुख्यवक्तृमहोदयस्य परिचयं कर्तुं सादरं प्रार्थयामि मानो महोदयं, यत् सः मुख्यातिथिमहोदयस्य परिचयं कुर्यात्। मानो महोदय। सर्वेभ्यः नमो नमः। मुख्यातिथिमहोदयस्य परिचयं कारयामि। अस्माकं मध्ये उपस्थितः अस्ति आचार्य रोहित शर्मा महोदय। महोदय मूलतः हिमाचलप्रदेशीय अस्ति। महोदयस्य ग्रामः जेरहग्रामः कुनिहार क्षेत्रे संस्कृतभारत्याः अर्की जनपदे सोनल्मण्डले अस्ति। महोदयस्य विद्यालयस्य नाम बेसिल वुड्स नेचर विद्यालयः बेङ्गलूरुनगरे महोदय कार्यं करोति। महोदयस्य अध्ययनं केन्द्रीयसंस्कृतविश्वविद्यालय राजीव गान्धी शृङ्गेरी परिसरे जातम्। महोदयेन कर्णाटकराज्यस्तरीय स्पर्धायां वर्षद्वयं यावत् प्रथमं स्थानम् अवाप्तम्। इतोपि बहुषु स्पर्धासु पुरस्कारान् प्राप्तवान् अस्ति। महोदयेन लोमकाशः गुरुकुले व्याकरणशास्त्रम् अध्यापितं वर्षेकं यावत्। सम्प्रति महोदय बेसिल वुड्स नेचर विद्यालय बेङ्गलूरुनगरे केसी इति संस्थामाध्यमेन ऑनलाइन द्वारा भगवद्गीता अमरकोशस्य अध्यापनं कारयति। पुनः एतासु संस्थासु संस्कृतशिक्षका अस्ति। अत्र विश्वस्तरीय छात्रा भवन्ति। महोदय संस्कृतभारत्याः कार्यकर्ता अस्ति। महोदय अक्षरं गिरिनगरे लेखकानुवादवर्गे भागं गृहीतवान् अस्ति। एतादृशा महोदया अस्माकं मध्ये उपस्थिता अस्ति। इतोपि अत्र उपस्थितः समेषामपि ज्येष्ठाः दायित्ववन्तः कार्यकर्तॄणां स्वागतं विहरामि। धन्यवादः। महोदयाय धन्यवादः। इदानीम् अग्रिमक्रमे पञ्चाङ्गं वक्तुं निवेदयामि दीपिका महोदयां, यत् सा पञ्चाङ्गं वदेत्। दीपिका महोदया। आम्, समेभ्यो नमो नमः। अद्यतनं पञ्चाङ्गं युगाब्दः त्रयोविंशतिः+1,500 विक्रमी संवत् 8सप्ततिः+2,000 राक्षसनामसंवत्सरः सूर्यः दक्षिणायनं शरदऋतुः आश्विनमासः शुक्लपक्षः द्वादशी तिथिः रविवासरः शतभिषा-नक्षत्रं वृद्धियोगः बालवकरणः सर्वेभ्यः शुभं भूयात्। भगिन्यै धन्यवादः। इदानीं सुभाषितं वक्तुं निवेदयामि गौरवत्री महोदयं, यत् सः सुभाषितं वदेत्। गौरवत्री महोदय। सर्वेभ्यो नमो नमः। अथ सुभाषितम्। येषां न विद्या न तपो न दानं ज्ञानं न शीलं न गुणो न धर्मः ते मर्त्यलोके भुवि भारभूता मनुष्यरूपेण मृगाश्चरन्ति। श्लोकस्य भावार्थः एवं ये जनाः विद्यां न प्राप्तवन्तः, विद्यार्जनं न कृतवन्तः, तथा च तपस्यामपि न कृतवन्तः, न च कदापि दानं कृतवन्तः, तथा च ज्ञानरहिताः सदैव असदाचारमेव आचरितवन्तः, ते सद्गुणविहीनाः धर्मरहिता च सन्ति। तादृशाः जनाः अस्मिन् भूलोके केवलं मनुष्यरूपेण पशवः सन्ति। एतादृशानां जनानां जीवनं पशुतुल्यं भवति इत्याशयः। ओम्।
महोदयाय धन्यवादः। इदानीं स्तोत्रं वक्तुं निवेदयामि अभिमन्यु गोस्वामी महोदयं, यत् सः स्तोत्रं वदेत्। अभिमन्यु गोस्वामी महोदय। अभिमन्यु गोस्वामी महोदय अस्ति खलु? प्रायः नास्ति। अस्तु, तर्हि अग्रे संस्कृतवार्तावदनार्थं निवेदयामि कुशाग्रत्रि महोदयं, यत् सः संस्कृतवार्ता वदेत्। कुशाग्रत्रि महोदय। नमस्य भायै, गुरुभ्यो नमः। वार्ताः। राष्ट्रम् अचिरम् एव प्राप्स्यति स्वीयम् 100 कोटिसूच्यौषधलक्ष्यम्। हिमाचलप्रदेशस्य विश्वप्रसिद्ध पैराग्लाइडिंग स्थलं बीड बिलिंग इत्यत्र प्री-विश्वकप प्रतियोगितायाः आयोजनं जनवरी मासे आयोज्यते। भाजपादलस्य विरोधे कार्यं कुर्वन्तः 3 कार्यकर्तारः निलम्बिताः। प्रदेशस्य महाविद्यालयेषु स्नातककक्षासु छात्राः सम्प्रति 25 अक्टूबर पर्यन्तं स्वीकर्तुं शक्नुवन्ति प्रवेशः। संस्कृतबाला ईशा शुक्लः इत्यनया कृतं शस्त्रपूजनं खड्गकलाप्रदर्शनं च मतदानकेन्द्रे मतदानं कृत्वा अन्यान् प्रेरयिष्यति। 4,100 वर्षीयः देशस्य प्रथममतदाता श्याम शरण नेगी-वर्यः। IPL स्पर्धा CSK चेन्नई सुपर किंग्स दलेन प्राप्तं स्वीयं 4थं विजयम्। धन्यवादः। महोदयाय कोटिशः धन्यवादः। इदानीं गीतं गातुं निवेदयामि दीपांक्षा महोदयां, यत् सा गीतं गायेत्। दीपांक्षा महोदया। दीपांक्षा महोदया अस्ति खलु? नास्ति। कश्चन अन्यः यदि वक्तुम् इच्छन्ति। अन्यः कोऽपि गीतं गातुम् इच्छन्ति चेत्? अस्तु, अहमेव। भवान् एव गायतु तर्हि। आम्। सम्यक्, बहु उत्तमम्। ओम सागरं सागरीयं नमामो वयं सागरं सागरीयं नमामो वयं काननं काननीयं नमामो वयं पावनं पावनीयं नमामो वयं पावनं पावनीयं नमामो वयं भारतं भारतीयं नमामो वयं भारतं भारतीयं नमामो वयं पर्वते सागरे वासमे भूतले प्रस्तरे वागते पावने संगमे भव्यभूतं कृतं संस्मरामो वयं भव्यभूतं कृतं संस्मरामो वयं भारतं भारतीयं नमामो वयं भारतं भारतीयं नमामो वयं वीरता यत्र जन्माश्रिता संगता संस्कृतिर्मानवीया कृता वागता वीरता यत्र जन्माश्रिता संगता संस्कृतिर्मानवीया कृता वागता दैव सम्मानितं पावनं सम्पदं दैव सम्मानितं
पावनं सम्पदं भारतं भारतीयं नमामो वयं भारतं भारतीयं नमामो वयं कोकिला काकली माधवी माधुरी पुष्प सम्मानिता यौवना वल्लरी षट्पदा नामिहा मोददं गुञ्जनं षट्पदा नामिहा मोददं गुञ्जनं भारतं भारतीयं नमामो वयं भारतं भारतीयं नमामो वयं सागरं सागरीयं नमामो वयं सागरं सागरीयं नमामो वयं काननं काननीयं नमामो वयं पावनं पावनीयं नमामो वयं पावनं पावनीयं नमामो वयं भारतं भारतीयं नमामो वयं भारतं भारतीयं नमामो वयं भारतं भारतीयं नमामो वयं धन्यवादः मधुरं गीतं गीतवान् तर्हि कुशाग्रमहोदयस्य पुनः कोटिशः धन्यवादः। तर्हि अग्रिमक्रमे अधुना विशिष्टव्याख्यानार्थं सादरं प्रार्थयामि अस्माकं साप्ताहिकमेलनस्य मुख्यातिथिमहोदयम् आचार्य रोहितशर्मावर्यं यत् महोदयः स्वव्याख्यानं प्रस्तुयात्। आचार्य रोहित शर्मा महोदय। सर्वेभ्यो नमस्कारः। शारदा शारदां भोजवदना वदनाम्बुजे सर्वदा सर्वदास्माकं सन्निधिं कुर्यात्। येनाक्षरसमाम्नायम् अधिगम्य महेश्वरात् कृत्स्नं व्याकरणं प्रोक्तं तस्मै पाणिनये नमः। श्रीगुरुभ्यो नमः। नमस्सभायै। सर्वेभ्योऽपि संस्कृत अनुरागिभ्यः मम नमस्कारान् अत्र सूचयित्वा अस्मिन् सत्रे किञ्चित् अग्रे सरामः। मम ध्वनिः सम्यक् श्रूयते किल? श्रूयते महोदय। यदि मध्ये किमपि दोषः भवेत् तर्हि कृपया मां सूचयन्तु, तदनुगुणं पुनः परिष्काराः क्रियन्ते। अस्तु। सर्वेषामपि अत्र उपस्थितान् ज्येष्ठान् चरणयोः ज्येष्ठान् प्रणिपत्य तथा च ये तावत् सर्वेपि अत्र उपस्थिताः संस्कृत अनुरागिणः, संस्कृतम् अध्येतारः, संस्कृत भविष्याः, तान् सर्वान् अपि अभिनन्द्य मत्कर्मणि अहम् अग्रे सरामि। अत्यन्तं धन्यवादः प्रदीप शर्मा महोदयस्य, संस्कृतभारती देहरा प्रान्तस्य च यैः मादृशस्य अत्यन्त नाम ज्ञानविहीनस्य अत्र व्याख्यानः आवश्यकः इति नाम आग्रहः कृतः। मम व्याख्यानेषु भवद्भिः यदि किमपि लभ्यते तर्हि तत् मम सौभाग्यम्। अपि च यदि दोषाः भवन्ति तर्हि आदावेव अहं क्षमामत्र याचे, येन यत् समीचीनाः ये विषयाः भवन्ति तानेव अत्र कृपया गृह्णन्तु।
इति उक्त्वा विषयः तावत् अत्र मया चितः अस्ति लौकिकं संस्कृतम् इति। लौकिकं संस्कृतम् इत्युक्ते किं नाम लौकिकं संस्कृतम् इति प्रश्नः आदौ एव भवति। मम एतस्य विषयस्य चयने अस्ति काचित् तत्र मम मतिः अथवा अस्ति तत्र कश्चन उद्देश्यः अपि। सः उद्देश्यः कः इत्युक्ते संस्कृतं लोकभाषा आसीत् इति अस्माभिः बहुधा श्रूयते, प्रमाणानि अपि तत्र तत्र दृश्यन्ते। तानि एव प्रमाणानि अत्र एकीकृतानि वर्तन्ते। तेषु च प्रमाणेषु यथामति मया विचारः अत्र प्रस्तूयते। विशेषस्तावत् महाभाष्यम् आधारीकृत्य अत्र व्याख्यानं प्रस्तूयते। कतिचन अंशाः रामायणतः अपि स्वीक्रियन्ते। मुख्यरूपेण तु संस्कृतछात्राः वैयाकरणाः वयं सर्वे अपि सूत्रमेकं यः अधीते सोऽपि वैयाकरणः इति आशयेन सर्वेपि वयमत्र वैयाकरणाः इति कारणेन महाभाष्यस्थाः एव अधिकाः विषयाः मया अत्र गृहीताः। अस्तु तावत्। एतस्य कार्यक्रमस्य आरम्भे एव सञ्चालकमहोदयः भारतीयाः वयं मङ्गलाचरणम् अस्माकं पद्धतिरस्ति, अतः मङ्गलाचरणम् अस्माभिरवश्यं कर्तव्यमेव इत्युक्तम्। एतेनैव ज्ञायते अस्माकं भाषा संस्कृतम् आसीत्। संस्कृतशब्दस्य सम्यक् कृतं संस्कृतम् इति आशयः भवति। संस्कारयुक्ता भाषा संस्कृतभाषा इत्यपि अस्माभिः बहुधा श्रूयते। तत्र तावत् कतिचन विषयाः ये अत्र प्रस्तोतव्याः भवन्ति ते अत्र उच्यन्ते। आदावेव महाभाष्यस्थाः कतिचन विषयाः अत्र प्रस्तूयन्ते। तस्मात् पूर्वं संस्कृतं नाम मृतभाषा इति बहुधा श्रूयते, बहुधा वदन्ति, बहुधा अस्माभिः श्रुत्वा इदानीं ज्यामिता अपि जाता अस्ति इति मम भाति। तथापि संस्कृतं न मृतभाषा अपि तु अमृतभाषा इति कैश्चित् बहुधा उक्तं, नाम संस्कृतविद्वद्भिः। तमेव वाक्यम् अत्र अहमपि स्मारयामि। संस्कृतं न मृतभाषा अपि तु अमृतभाषा इति। तत्र तावत् महाभाष्ये नाम लोकभाषा संस्कृतम् आसीत् इत्यत्र कतिचन प्रमाणानि दृश्यन्ते। तानि च प्रमाणानि कानि इत्युक्ते षष्ठीस्थाने योगा इति किञ्चित् सूत्रमस्ति। तस्मिन् सूत्रे महाभाष्ये एकः लौकिकः दृष्टान्तः दृश्यते। कोऽसौ लौकिकदृष्टान्तः इति चेत् तत्र उच्यते तद्यथा लोके कश्चित् कञ्चित् पृच्छति ग्रामान्तरं गमिष्यामि पन्थानं मे उपदिशतु इति। अर्थात् तत्र भाष्यकारः किमपि नाम एकं विषयं तत्र प्रतिपादयन् अस्ति। तत्र एकः एषः दृष्टान्तरूपेण वर्तते। स च कः इत्युक्ते कश्चन लोके यथा कोऽपि पृच्छति अहं ग्रामान्तरं गन्तुम् इच्छामि, मम कृते मार्गं प्रदर्शयतु। अस्माकमपि लोके एतादृशाः अनुभवाः बहुधा लभ्यन्ते एव। स तस्मै आचष्टे अमुष्मिन् अवकाशे हस्तदक्षिणो गृहीतव्यः, अमुष्मिन् अवकाशे हस्तवाम इति। इदानीं पुरतः गत्वा किञ्चित् वामहस्तं गच्छतु, तत्र वामहस्तं गत्वा पुनः दक्षिणहस्तं गच्छतु, एवं नाम लेफ्ट् रैट् कृत्वा भवान् स्वमार्गं प्राप्नोति। भवतः यत् उद्देश्यम् अस्ति, भवतः यत् स्थानमस्ति, गम्यं स्थानमस्ति, तत्र भवान् प्राप्नोति इति तत्र कश्चन लौकिकः कश्चन दृष्टान्तः दर्शितः। एवञ्च अग्रे इतोपि तत्र उच्यते यस्तत्र तिर्यक् पथो भवति न तस्मिन् सन्देहः इति कृत्वा नासौ उपदिशति। यदि कश्चन तिर्यक् मार्गः एव भवति तर्हि तु कोऽपि तं न उपदिशति इति कश्चन सामान्यः विषयः। एतेन विषयेन कथं ज्ञायते लोकभाषा संस्कृतम् आसीत् इति चेत् भाष्यकाराः यदि लोकभाषा संस्कृतं न भविष्यत् तर्हि एतादृश दृष्टान्तानाम् उपस्थितिरेव न भविष्यत्। यतोहि समाजे वयं यथा यादृशं पश्यामः
तत् तथा तादृशमेव अस्माकं साहित्ये वयं लिखामः। साहित्यं तावत् समाजस्य दर्पणं भवति इत्यपि साहित्यिकाः वयं सर्वेपि जानीमः एव। एवमेव कश्चन हास्यप्रदः विषयः कैश्चित् उक्तः आसीत्। तत्र भगवद्गीतायाम् एकः श्लोकः अस्ति, अक्षराणाम् अकारोऽहम् इति। भगवान् श्रीकृष्णः वदति अक्षराणाम् अकारोऽहम्। तत्र तावत् अक्षराणाम् एकारः अहम् इति कोऽपि न वदति। ए इत्युक्ते ABCD, ए फार् एपल्। अक्षराणाम् ए अहम् इति न उक्तम् अस्ति, अकारोऽहम् इत्युक्तम्। एतादृशाः नाम लघु लघु दृष्टान्ताः अपि भगवद्गीतायाः अथवा भाष्यस्य लोकभाषा नाम संस्कृतभाषा आसीत् पूर्वमपि, लोकभाषा अपि सा आसीत् इति दर्शयति। अग्रिमः च तावत् विषयः। महाभाष्ये एव एकः ग्रामस्य कश्चन नियमः उच्यते। ग्रामः नाम कीदृशः भवति स्म पूर्वम् इति। तत्र तावत् शालासमुदायो ग्रामः इत्युच्यते स्म। नाम को नाम ग्रामः इति चेत् शालासमुदायः ग्रामः। नाम यः ग्रामः नाम शालायाः समुदायः, नाम न केवलम् एका शाला अपि तु बहूनां शालानां, बह्वीनां शालानां समुदायः ग्रामः इत्युच्यते स्म। एवञ्च महाभाष्ये एव कश्चन एकः बहु नाम अत्यन्त रोचकः यः भागः अस्ति, सः तावत् वर्तते स्थानिवदादेशो नल्विधौ इति सूत्रे। स्थानिवदादेशो नल्विधौ इति सूत्रे तावत् किमुच्यते? तस्य सूत्रस्य प्रत्याख्यानं यदा क्रियते तदा कतिचन वाक्यानि तत्र उच्यन्ते। प्रत्याख्यानं नाम कस्यचित् सूत्रस्य नाम आवश्यकता नास्ति, तत्सूत्रं यदि नास्ति तद्विना अपि कार्यं यथा सम्भवति तादृशानि। तद्विषयेपि पुनः शेखरादिषु विचारः कृतः वर्तते, सः च अन्यः विषयः। प्रत्याख्यानं नाम केवलम् अत्र प्रायोगिकरीत्या कार्यं नास्ति, यदि अदृष्टं किमपि आवश्यकं तर्हि तु सूत्राणि आवश्यकानि एव इति शेखरादिषु विचारः कृतः। भवतु, सः अन्यः विषयः। अत्र तावत् प्रत्याख्यानावसरे कतिचन लौकिकाः दृष्टान्ताः दृश्यन्ते। ये च दृष्टान्ताः गुरुत्वाकर्षणमपि दर्शयन्ति। नाम संस्कृतभाषायां गुरुत्वाकर्षणमपि नाम भाष्यकारैः बहुपूर्वं प्रतिपादितः वर्तते, यश्च आङ्ग्लैः बहुवनन्तरम् उक्तः वर्तते। स च गुरुत्वाकर्षणसिद्धान्तः भाष्यकारैः इत्थं प्रतिपादितः। तत्र तावत् अन्तरतमवचनं च इति कञ्चित् वार्तिकं, प्रत्याख्यानवार्तिकम् एतत्। एतस्मिन् वार्तिके तथा गावो दिवसं चरितवत्यः यः यस्याः प्रसवो भवति तेन सह शेरते, तथा यानि एतानि गोयुक्तानि संघुष्टकानि भवन्ति तानि अन्योन्यं पश्यन्ति शब्दं कुर्वन्ति इति कश्चन लौकिकः दृष्टान्तः। नाम यथा गोसमुदायः वर्तते, गोवत्साः अपि तत्र भवन्ति। कश्चन गोसमुदाये गोवत्सः यदि भवति तर्हि सः गोवत्सः आदिनम् अरण्ये सर्वत्र अटन्ति, परन्तु अन्त्यसमये तु रात्रिकालः यदा भवति तस्मिन् समये सुमाता यत्र शेते तत्रैव आगत्य सोऽपि शेते। यदि सुमात्रं सः न प्राप्नोति तर्हि तु शब्दं करोति इति कश्चन विषयः तत्र उक्तः, लौकिकः दृष्टान्तः एषः। एतादृशाः सरलाः लौकिकदृष्टान्ताः एव अस्मान् प्रदर्शयन्ति यत् लोकभाषा संस्कृतम् आसीत्। यतोहि यदि लोकभाषा संस्कृतं न भविष्यत् तर्हि तावत् सरलरीत्या भाष्यस्य लेखनं प्रायः न भविष्यत् इति अहं चिन्तयामि। भवतु अग्रे तावत् गुरुत्वाकर्षणस्य कश्चन मया विचारः प्रस्तुतः, स च विचारः अत्र आयाति। तत्र उक्तमस्ति तद्यथा लोष्ठः क्षिप्तो बाहुवेगं गत्वा नैव तिर्यग्गच्छति न ऊर्ध्वम् आरोहति, पृथ्वीविकारः पृथ्वीम् एव गच्छति आन्तर्यतः इति अस्ति तत्र विषयः। इदानीं शिलाखण्डः एकः अस्माभिः यदि उपरि क्षिप्यते, नाम आकाशं यदि वयं शिलाखण्डं, बाल्ये अस्माभिः सर्वैः अपि एषः प्रकल्पः बहुधा कृतः स्यादपि, कः दूरं क्षिपति शिलाखण्डम् इति।
अथवा कन्दुकमपि अस्माभिः बाल्ये बहुधा क्रीडितं स्यात्। नाम कः उपरि क्षिपति अनन्तरं तस्य ग्रहणं च। तत्तावत् अस्माभिः तस्मिन् समये ये विषयाः दृष्टाः, शिलाखण्डं यदि वयम् उपरि क्षिपामः तर्हि सः अन्तरिक्षे न गच्छति, नाम उपरि एव गच्छन् न भवति सः। यावत् वयं तत्र वेगं स्थापयामः सः शिलाखण्डः तावानेव वेगेन उपरि गच्छति, ततःपरम् अधः पतति। एषः एव गुरुत्वाकर्षणस्य सिद्धान्तः। नाम पृथिवीविकारः वर्तते शिलाखण्डः। नाम शिलाखण्डम् इत्युक्ते मृत्तिकायाः पृथिवीविकारः, तस्मात् पृथिवीविकारः पृथिवीमेव अधिगच्छति इति तत्र गुरुत्वाकर्षणस्य सिद्धान्तः कश्चन वर्तते। अस्तु, एवमेव द्वितीयः विषयः तत्र वर्तते, या एताः आन्तरिक्ष्यः सूक्ष्माः आपः तासां विकारो धूमः स आकाशदेशे निवाते नैव तिर्यग्गच्छति न अवाग् आरोहति अवरोहति। अविकारः अपः एव गच्छति आन्तर्यतः। एवमेव आपः विकारः, आपः इत्युक्ते जलम्, अप् इत्युक्ते जलम्। तत्र तावत् जलस्य विकारः यः भवति, नाम अन्तरिक्षे जलस्य सूक्ष्मकणाः सर्वदा तिष्ठन्ति एव इति वयं जानीमः। धूमस्य विकारः सः। अन्तरतम्यात् अन्तिमसमये तावत् नाम ये धूमस्य विकाराः भवन्ति ते सर्वदा आकाशदेशमेव गच्छन्ति इति तत्र एषः अपि धूमस्य विकारः तत्रैव नाम आकाशदेशमेव गच्छति इति तत्र कश्चन विषयः वर्तते। एषोपि गुरुत्वाकर्षणस्य एव नाम सिद्धान्तः। नाम यस्य यः विकारः भवति स तत्रैव प्राप्नोति इति कश्चन विषयः मया नाम अत्र दृश्यते। स च विषयः अस्माभिः अत्र सर्वदा स्मर्तव्यः। रामायणे तावत् लोकभाषा संस्कृतम् आसीत्, अथवा सामान्यः जनः अपि संस्कृतभाषायां व्यवहरति स्म इत्यस्य कश्चन कतिचन उदाहरणानि अस्माभिः श्रूयन्ते। तत्र तावत् किष्किन्धः काण्डस्य तृतीयसर्गे यदा आञ्जनेयः श्रीराम लक्ष्मणयोः मेलनार्थं गच्छति, तस्मिन् समये तेषां यदा सम्भाषणं भवति, अपि च सम्भाषणावसरे आञ्जनेयः यादृशीं भाषां प्रयुङ्क्ते तस्याः वर्णनं लक्ष्मणेन श्रीरामं प्रति यत्कृतं वर्तते तदत्र अस्मिन् श्लोके वर्तते। स च श्लोकः नानृग्वेदविनीतस्य नायजुर्वेदधारिणः नासामवेद विदुषः शक्यमेवं विभाषितुम् इति 28तमः श्लोकः एषः। अर्थात् न अनृग्वेदविनीतस्य, अर्थात् यः ऋग्वेदस्य अध्ययनं न कृतवान्, यः यजुर्वेदं न धृतवान्, अर्थात् अध्ययनं न कृतवान्, यः सामवेदं न जानाति, सः एतादृशीं भाषां वक्तुं न शक्नोति। अर्थात् तादृशी मृदुभाषा अत्यन्तं सामान्यं सरलं हृदयं मनोरञ्जनयुक्ता सा भाषा आञ्जनेयेन भगवता आञ्जनेयेन तत्र प्रयुक्ता आसीत्। एवञ्च अग्रिमे तत्र उच्यते नूनं व्याकरणं कृत्स्नम् अनेन बहुधा श्रुतं बहुव्याहरतानेन न किञ्चिदपभाषितम् इति। अत्र तावत् नूनं व्याकरणं कृत्स्नम् इत्यस्ति। बहुधा अनेन बहुधा श्रुतं, न एकवारं न द्विवारं न त्रिवारं, बहुधा श्रुतं, बहुवारं व्याकरणाध्ययनम् एतेन अवश्यं कृतं वर्तते। अत एव एतादृशी नाम भाषा एतेन अत्र प्रयोक्तुं शक्यते। बहुव्याहरतानेन न किञ्चिदपभाषितं। भाष्यकाराः अपि तावत् तत्र वदन्ति एकः शब्दः सम्यक् ज्ञातः सुप्रयुक्तः स्वर्गे लोके च कामधुग्भवति इति। नाम कस्यचित् शब्दस्य अस्माभिः यदि प्रयोगः समीचीनतया कृतः, एकस्य यदि शब्दस्यापि प्रयोगः सुस्पष्टतया समीचीनतया प्रक्रियादृष्ट्या
यथा रामशब्दः यदि अस्माभिः प्रयोक्तव्यः तर्हि सः रामशब्दः रमुक्रीडायां धातोः निष्पन्नः पुनः प्रथमाविभक्तौ तत्र सुप्रत्यये जाते सकारस्य विसर्गः सर्वं जातं रामः इति तत्र अभवत् रमन्ते योगिनः इति अर्थः येन तत्र ज्ञातः। एतादृशस्य रामशब्दस्य प्रयोगे तस्य तावत् अन्ये के अर्थाः कुत्र कुत्र कस्य शब्दस्य प्रयोगः कर्तव्यः इति सर्वं मनसि निधाय यदि केनचित् कश्चन प्रयोगः क्रियते तर्हि सः प्रयोगः स्वर्गे लोके च कामधुग् भवति इति उच्यते। एतादृशाः अपि नाम अत्रापि उच्यते न किञ्चित् अपभाषितं किञ्चिदपि अपभाषणं न कृतम्। अपभाषणम् इत्युक्ते न केवलं व्याकरणरीत्या अपि तु सामान्यतया कुत्रचित् प्रदेशेषु यस्य शब्दस्य प्रयोगः कर्तव्यः तत्स्थाने अपरस्य शब्दस्य प्रयोगः यदि अस्माभिः क्रियते सोऽपि अपशब्द एव उच्यते। इदानीम् अस्माकम् अत्र लोकाचारं यत् वदामि हिमाचलेषु तावत् किम् उच्यते कश्चन प्रयोगः अस्ति लकड़ी काटना इत्युक्ते लकड़ी काटने जा रहे हैं। तो लकड़ी काटने जा रहे इत्युक्ते लकड़ी इत्युक्ते अस्माकं प्रदेशेषु यदा वयं कुत्रापि कश्चन मृतः तस्य निमित्तं यदि नाम नाम काष्ठकर्तनार्थं यदि वयं गच्छामः तर्हि तत्र लकड़ी काटना इति प्रयोगः अथवा लकड़ी डालने जा रहे हैं इति प्रयोगः। तथैव यदि कश्चन उत्तमः कार्यक्रमः अस्ति नाम विवाहादिषु यदि काष्ठकर्तनम् अस्ति तर्हि तत्र लकड़ी काटना इति प्रयोगः असाधुः भवति। तत्र वयं समिधा काटने जा रहे हैं इति वदामः, समित् इति प्रयोगः तत्र भवति। नाम लकड़ी समित् प्रयोगः अर्थः समानः एव परन्तु नाम नाम तत्र प्रसङ्गभेदेन कृतः सः प्रयोगः अपशब्दः भवति इत्यपि तत्र संस्कृतभाषायामपि बहुधा एतादृशाः प्रयोगाः अस्माभिः अवश्यं श्रूयन्त एव। अस्तु, कतिचन विषयाः इतोपि लोकभाषा संस्कृतम् आसीदिति इत्यस्य अस्माभिः अत्र प्रस्तुतुं किञ्चित् प्रयत्नः क्रियते। तत्रैव भाष्ये तावत् एकः नाम पस्पशान्निके एव कश्चन विषयः वर्तते। नाम लोकतः एव सर्वेषां शब्दानां सिद्धिः यदि भवति तर्हि शास्त्रेण किं क्रियते इति। लोकतः एव सर्वे नाम शब्दनिष्पत्ते अर्थनिर्णये किं शास्त्रेण क्रियते इति तत्र कश्चन प्रश्नः भवति। अर्थात् एतेन प्रश्नेन किं ज्ञायते, सर्वेपि शब्दाः लोकतः एव सिद्धाः। लोकतः सिद्धाः इत्यस्य कः अर्थः? लोकतः सिद्धाः इत्युक्ते लोके प्रयुक्ताः सन्ति ते शब्दाः। लोके कथं प्रयुक्ताः? लोकभाषा संस्कृतम् आसीत् इत्येव इत्यतः एव लोके प्रयुक्ताः ते शब्दाः। अतः उच्यते लोकतः अर्थप्रयुक्ते शास्त्रप्रयोगेण धर्मनियमः, शास्त्रेण धर्मनियमः क्रियते। अर्थात् यद्यपि लोकेन सर्वे शब्दाः सिद्धाः तथापि शास्त्रेण तत्र धर्मनियमः क्रियते, स च सिद्धान्तः भवतु। एवमेव भाष्ये अन्यान्यपि कतिचन उदाहरणानि भवन्ति। गच्छति इति अर्थे शवतिः इति प्रयोगः काम्बोजेषु श्रूयते। भाष्ये एव एते अपि कतिचन उदाहरणानि सन्ति। हम्मति सुराष्ट्रे, गच्छति इत्यस्मिन् अर्थे हम्मति इति प्रयोगः क्रियते। एवमेव रंहति प्राच्यमध्येषु। एवमेव दातिः, लवनार्थे दातिः इति प्रयोगः प्राच्येषु भवति, दात्रम् इति प्रयोगः उदीच्येषु इति अपि। नाम एतादृशाः सर्वेपि शब्दाः लोके तस्मिन् समये प्रयुक्ताः आसन्। अतः एतैः अपि प्रयोगैः ज्ञातुं शक्यते यत् लोकभाषा संस्कृतम् आसीत्। अस्तु, इतोपि एकम् उदाहरणं पश्यामः। भाष्ये एव ऋलृक् इति सूत्रे लिकारोपदेशः किमर्थः इति कश्चन प्रश्नः क्रियते। नाम ऋलृक् इति सूत्रे लिकारः किमर्थः, लिकारस्य किं प्रयोजनं पठनस्य इति कश्चन विषयः अस्ति। तदा उच्यते लिकारोपदेशः तावत् अशक्तिजानुकरणार्थः इति किञ्चित् तत्र वाक्यमस्ति। अशक्तिजानुकरणार्थः नाम अशक्त्या कयाचित् ब्राह्मण्या ऋतक इति प्रयोक्तव्ये लितक इति प्रयुक्तं। नाम कश्चन ऋतक इति काचित् ब्राह्मणी अस्ति, सा ऋतक इति प्रयोक्तुम् इच्छति, परन्तु वयमपि बाल्ये नाम अस्माकमपि किं भवति स्म,
सरलतया अहं स्वकीयं यदि वदामि मम नाम रोहितः अस्ति, परन्तु प्रायः सप्तमवर्षपर्यन्तम् अष्टमवर्षपर्यन्तं वा मम र उच्चारणमेव न भवति स्म। तर्हि मां कोऽपि भवतः नाम किमिति यदि पृच्छति स्म तर्हि मम नाम लोहित् शर्मा इति वदामि स्म। लोहित् इत्येव प्रयोगः आसीत् तत्र, यतोहि न वक्तुं शक्यते स्म रकारः रलयोः अभेदत्वात्। स एव अत्रापि भाष्यकारैः प्रदर्शितः वर्तते। कयाचित् ब्राह्मण्या अशक्त्या, नाम शक्तिः तत्र ऋकारः प्रयोक्तुं तत्र नास्ति इति कारणेन लकारः तत्र प्रयुक्तः। तर्हि ब्राह्मणी लितक इत्यत्र अपि सन्ध्यादिकार्याणि भवेयुः, लकारस्यापि अच्त्वं भवेत् इत्येतदर्थं तत्र लिकारोपदेशः कृतः। भवतु, स च सैद्धान्तिकः विषयः, सः अस्माकम् अधुना नाम तत्र अयोग्यः इदानीन्तन विचारे। विषयः अत्र तावत् एषः एव। तस्मिन् समये अपि नाम प्रयोगाः एतादृशाः भवन्ति स्म। नाम लोके संस्कृतं अस्माभिः पूर्वमपि तस्मिन् समयेपि प्रयुज्यते स्म। अत एव एतादृशाः प्रयोगाः भाष्ये बहुधा श्रूयन्ते। न केवलम् एते प्रयोगाः सन्ति, अपि तु कोटिशः एतादृशाः प्रयोगाः महाभाष्ये अत्यन्तं गूढरीत्या, अत्यन्तं सरलरीत्या च भाष्यकारैः भगवद्भिः पतञ्जलिभिः तत्र प्रयुक्ताः वर्तन्ते। तान् च प्रयोगान् वयं सर्वे अपि स्व नाम अनुसन्धानेन अत्र यदि उपस्थापयामः, प्रतिदिनं वयं यदि किञ्चित् भागम् एतस्य नाम परिशीलयामः, तर्हि नूनम् एतेन अस्माकं सर्वेषामपि लाभः भविष्यति। ज्येष्ठाः सर्वेपि अत्र गुरवः अस्माकम् अवश्यं सर्वदा मार्गदर्शनं कुर्वन्ति एव। तेषां च मार्गदर्शनम् अस्माभिः सर्वदा स्वीकर्तव्यम् एव। यद्यपि अन्येपि कतिचन विषयाः तत्र वर्तन्ते, तदपि एकं विषयम् अहम् अत्र उपस्थापयितुम् इच्छामि। कश्चन नाम श्लोकः नाम एतत् वर्तते, नाम हास्यरूपेण अपि एतत् स्वीकर्तुं शक्यते। अनन्तरं तत्र यदि अर्थं स्वीकर्तुं यदि भवन्तम् इच्छन्ति तर्हि तदपि स्वीकर्तुं शक्नुवन्ति, परन्तु एतत् किमपि वैयक्तिकरूपेण तु अत्र न प्रयुज्यते। कश्चन श्लोकः अस्ति, तदेव सामान्यतया प्रयुज्यते। स च श्लोकः वर्तते, आशीर्वादो न स्वीकर्तव्यः। एषः श्लोकः अपि लोकभाषा संस्कृतम् आसीदित्येतद् इति बोधयति। नाम आशीर्वादो न स्वीकर्तव्यः मरुस्थलनिवासिनां, शतायुरिति वक्तव्ये हतायुरिति कथ्यते। नाम तत्र जोधपुरे किञ्चित् कालं नाम कार्यं कृतमस्ति इत्यपि अनुभवः वर्तते। मरुस्थलनिवासिनः इत्युक्ते राजस्थान, जोधपुर इत्यादि स्थलेषु तत्र ते शकारस्य स्थाने हकारं प्रयुङ्क्ते। तदर्थमेव एषः श्लोकः वर्तते कि आशीर्वादो न स्वीकर्तव्यः। तेषां कदापि आशीर्वादः अस्माभिः न स्वीकर्तव्यः। किमर्थं न स्वीकर्तव्यः इत्युक्ते शतायुरिति वक्तव्ये हतायुरिति कथ्यते। शतायुर्भव इति वदति, सः तु शतायुरिति कथयति, परन्तु तस्य भावः किं भवति? हतायुः। अतः आयुः यस्य सः हतायुः। तस्मात् एकं किं स्वरभेदेन अपि तत्र महाभाष्ये कश्चन विषयः अस्ति। एकस्वरभेदेन सः राक्षसः तत्र पराजयं प्राप्तवान्, ते सुराः इति नाम उदाहरणे तत् वयं पश्यामः। तत्र तादृशं नाम स्वरभेदेन अपि अर्थभेदः भवितुम् अर्हति चेत् अत्र तु पूर्णतया एकस्य व्यञ्जनस्य एव भेदः इति कारणेन पूर्णतया तत्र अर्थभेदः भवत्येव। भवतु, मम च अत्र विषयः यः आसीत् स च तावत् लोकभाषा संस्कृतं पूर्वम् आसीत्, अधुनापि वर्तते, भविष्येपि भविष्यति एव इति तु अस्माकम् अवश्यं दृढनिश्चयः अस्ति एव। अत्र अस्माभिः नाम प्रयत्नः अवश्यं कर्तव्यः। सर्वैरपि अस्माभिः अत्र प्रयत्नः नूनं विधेय एव इति। कतिचन वाक्यानि दोषयुक्तानि, बहुत्र अत्र दोषाः यद्यपि सञ्जाताः, तथापि नाम सर्वेपि भवन्तः ज्येष्ठाः विद्वांसः, संस्कृत अनुरागिणः, संस्कृतक्षेत्रे कृतभूरिपरिश्रमाः, इदानीं च परिश्रमं कुर्वाणाः च भवन्तः इदानीं वर्तन्ते। तस्मात्
मादृशस्य एतस्य तुच्छ वचनानि श्रुत्वा यदि भवतां लाभः किञ्चिदपि जातः तर्हि एतत् मम सौभाग्यं। यदि दोषाः सञ्जाताः तर्हि अत्रैव नाम यदा मीटिङ्ग् लेफ्ट् भवति, मीटिङ्ग् यदा क्लोस् भवति तदा एव नाम मीटिङ्ग् एण्ड्, तत्रैव दोषम् अपि वयं स्थापयित्वा एव अन्यत्र नाम स्वस्वप्रकोष्ठं स्वगृहं भोजनार्थं गच्छामः इति कश्चन विषयः। इति एतावदेव अत्र अहम् उक्त्वा अन्यान् च सर्वान् अपि पुनः पुनः अत्र प्रणिपत्य प्राचार्यान् वेदव्यासपरिसरस्य प्राचार्यान् पुरुषोत्तममहोदयान् च अत्र अहं वारं वारं प्रणिपत्य प्रदीपमहोदयः यः एतादृशं सुअवसरम् अत्र मादृशस्य यद्यपि मम योग्यता नास्ति किञ्चिदपि, तथापि एतादृशस्य बृहत् नाम स्थले एतादृशं नाम अवकाशं मम कृते कल्पितवान् प्रदीपमहोदयः। भवतः कृते अपि अनन्तरं संस्कृतभारती देहरा जनपदस्य कृते अपि हार्दाः शुभाशयाः, हार्दं च धन्यवादं समर्पयित्वा अत्रैव मामकीनं वाक् उपसंहरामि। सर्वेषां कृते अपि धन्यवादाः, प्रणामाः। महोदयस्य कोटिशः धन्यवादाः यत् महोदयेन अस्माकं लौकिकं संस्कृतम् अस्मिन् विषये ज्ञानं कारितं। धन्यवादाः महोदयः। तर्हि इदानीं कालः अस्ति, तर्हि दीपाङ्क्षा भगिनी यदि गीतं गातुम् इच्छति चेत् तर्हि गीतं गीयेत्। दीपाङ्क्षा भगिनी। गीतं प्रस्तौमि। सुरससुबोधा विश्वमनोज्ञा ललितारिद्या रमणीया अमृतवाणी संस्कृतभाषा अमृतवाणी संस्कृतभाषा नैव क्लिष्टा न च कठिना नैव क्लिष्टा न च कठिना कवि कोकिल वाल्मीकि विरचिता कवि कोकिल वाल्मीकि विरचिता रामायण रमणीय कथा अतीव सरला मधुर मंजुला नैव क्लिष्टा न च कठिना व्यास विरचिता गणेश लिखिता व्यास विरचिता गणेश लिखिता महाभारते पुण्यकथा कौरव पांडव संगर मथिता कौरव पांडव संगर मथिता नैव क्लिष्टा न च कठिना। धन्यवाद। भगिन्यै धन्यवादाः। इदानीं सूचनाः प्रदातुं निवेदयामि विद्वत् परिषद् प्रमुखं डॉक्टर भूपेन्द्र कुमार ओझावर्यम्। नमो नमः सर्वेभ्यः। आदौ अहम् अत्र ये अस्माकं मध्ये विशिष्टवक्तारः वर्तन्ते श्रीमन्तः रोहित शर्मा महोदयाः, तेभ्यः भूरिशः धन्यवादान् विज्ञाप्य आत्मरण्यं प्रकटयामि। यतोहि एभिः महोदयैः बहुभिः तर्कैः साधितं यत् पूर्वम् अस्माकं लौकिकी भाषा संस्कृत भाषा आसीत् इति बहुभिः तर्कैः एभिः साधितं। तत्र बहुरमणीयं व्याख्यानम् अनेन दत्तं। तत्र व्याकरणम् अधिकृत्य, यतोहि षष्ठीस्थाने योगास्थाने उदादेशो नल् विधौ अनेकानि उदाहरणानि सूत्रेषु उद्धृत्य लौकिक प्रसंगे इमे दत्तवन्तः। अतः
एभ्यः युव विद्वांसः विद्वद्भ्यः एभ्यः जीव विद्वद्भ्यः भूरिशः कोटिशः धन्यवादान् प्रकटयामि। अग्रे एका सूचना वर्तते। अग्रिमे साप्ताहिक मेलने अस्माकं मध्ये विशिष्टा वक्तारः भविष्यन्ति। छन्दशास्त्र विषये विशिष्ट वक्तारः भविष्यन्ति। हिमाचल प्रदेशस्य गौरवभूताः आचार्याः, श्री हिमाचल आदर्श संस्कृत जंगलायाः प्राणभूताः आचार्याः, आचार्य हरिदत्त गवाडी महोदयाः, इमे साहित्य क्षेत्रे निष्णाताः वर्तन्ते। अन्य शास्त्रे च इमे कृतभूरि परिश्रमाः वर्तन्ते। तेषां व्याख्यानम् अग्रिम सप्ताहे साप्ताहिक मेलने भविष्यति। तदा विषयः भविष्यति छन्दो अध्ययनं। छन्दसा अध्ययनम् अस्माभिः कर्तव्यं। तदा किमर्थं छन्दो अध्ययनं कर्तव्यम् इति विषये किञ्चित् वक्तुम् इच्छामि। यतोहि छन्दोबद्धानि एव सर्वाणि काव्यानि भवन्ति वर्तन्ते च। महाकाव्यानि काव्यानि च छन्दोबद्धानि एव वर्तन्ते। महाकाव्यानां ज्ञानाय सम्यक् पठनाय ज्ञानाय च छन्दसां ज्ञानम् अपेक्षितं भवति। साहित्यशास्त्रे छन्दसां महती स्थानम् उपयोगिता च वर्तते। यतोहि भवन्तः पश्यन्तु, भगवता पाणिनिना छन्दसः प्रशंसा विषये उक्तं। छन्दसः पादौ तु वेदस्य, छन्दः पादौ तु वेदस्य, हस्तौ कल्पोऽथ पठ्यते, ज्योतिषामयनं चक्षु निरुक्तं श्रोत्रम् मुच्यते। शिक्षाघ्राणं तु वेदस्य, हस्तौ कल्पत पठ्यते, मुखं व्याकरणं स्मृतम् इत्यादि। तदा अनेन माध्यमेन वयं जानीमः, यदा येन प्रकारेण पदभ्यां विना वयं न चलितुं शक्नुमः, गतिम् अस्माकं गतिं न कर्तुं शक्यते, अस्माभिः गतिं न कर्तुं शक्यते। तद्वत् शास्त्रेपि विना छन्दसां ज्ञानं, विना छन्दसः ज्ञानं कदापि गतिर्न भविष्यति। अतः छन्दो अध्ययनम् आवश्यकं वर्तते। यदा छन्दसां ज्ञानं यदा भविष्यति, तदा सम्यक्तया वयं महाकाव्यानां काव्यानां च अध्ययनं वयं कुर्मः। एवं च छन्दसा प्रशंसा विषये भगवता कृष्णेन गीतायाम् उक्तं। गायत्री छन्दसामहं, छन्दसु मध्ये गायत्री छन्द अहम् अस्मि इति भगवता कृष्णेन प्रतिपादितम्। तादृशस्य छन्दस्य अध्ययनं भवेत्। एतत् सर्वं मनसि निधाय अस्मिन् पर्याये साप्ताहिक सम्मेलने छन्द विषयकम् अध्ययनं स्यात्। एतदर्थम् अस्माभिः चिन्तितं यत् अत्र आदर्श संस्कृत हिमाचल आदर्श संस्कृत महाविद्यालयस्य ये आचार्याः वर्तन्ते, ते कृतभूरि परिश्रमाः साहित्यशास्त्रे हरिदत्त उपाचार्याः डॉक्टर हरिदत्त गवाडी महोदयाः वर्तन्ते। ते समयं दास्यन्ति एवं सम्यक् अस्मान् उद्बोधयन्ति। इमे शोभनं व्याख्यानं करिष्यन्ति इति आशासे भवन्तः वयं सर्वे युक्ताः भवामः समयेन, येन प्रकारेण अस्य कार्यक्रमस्य सम्यक्तया लाभः स्यात्। एतदर्थम् अहं प्रार्थयामि, भवन्तः सर्वे समयेन युक्ताः भवन्तु। यदि वक्तारः बहवः भवन्ति तदा श्रोतृकृते तु श्रोतारः बहवः भवन्ति तदा तु वक्तुकृते तु मोदाय भवति। अतः अस्माकं संख्यायां वृद्धिः स्यात्, तदर्थम् अपि प्रयासः करणीयः। अतः विषयस्तु महत्त्वपूर्णं वर्तते छन्दो अध्ययनं।
एतस्य प्रसारादिकमपि स्यात्। अद्यतन व्याख्यानं तु अतीव समीचीनम् आसीत्, रमणीयं च आसीत्। तदर्थं सर्वेभ्यः धन्यवादार्हाः वर्तन्ते। अत्र सर्वेभ्यः धन्यवादान् प्रेक्षामि। एवम् अत्रैव विरमामि। अग्रिमे पर्याये साहित्यविषयकस्य छन्दसः अध्ययनं स्यात्, सम्यक्तया तस्य ज्ञानं स्यात्, अस्माकं कृते लाभाय स्यात् इति आशासे एवं चिन्तयामि। भवन्तः अपि प्रयासं कुर्वन्तु, येन प्रकारेण सम्यक्तया अस्य कार्यक्रमस्य साफल्यं स्यात्। धन्यवादः। महोदयाय धन्यवादः। अधुना शान्तिमन्त्रेण सभायाः सम्पूरितं कुर्मः। सर्वे भवन्तु सुखिनः, सर्वे सन्तु निरामया, सर्वे भद्राणि पश्यन्तु, मा कश्चित् दुःखभाग् भवेत्। ओम धन्यवादः।